पुन्नागवारिजातप्रभृति सुमस्रग्विभूषितग्रीवः। पुरगर्वमर्दनचणः पुरतो मम भवतु दक्षिणामूर्तिः। पूजितपदाम्बुजातः पुरुषोत्तमदेवराजपद्मभवैः। पूगप्रदकलानां पुरतो मम भवतु दक्षिणामूर्तिः। हालाहलोज्ज्वलगलः शैलादिप्रवरगणैर्वीतः। कालहं कृतिदलनः पुरतो मम भवतु दक्षिणामूर्तिः। कैलासशैलानलयो लीलालेशेन निर्मिता जानः। बालाब्जकृतावतंसः पुरतो मम भवतु दक्षिणामूर्तिः। चेलाजितकुन्ददुग्धोलोलः शैलाधिराजतनयायां। फालविराजद्वह्निः पुरतो मम भवतु दक्षिणामूर्तिः। न्यग्रोधमूलवासी न्यकृतचन्द्रो मुखाम्बुजातेन पुण्यैकलभ्यचरणः पुरतो मम भवतु दक्षिणामूर्तिः। मन्दारानतत तेर्वृन्दारकवृन्दवन्दितपदाभ्यः। वन्दारुपूर्णकरुणः पुरतो मम भवतु दक्षिणामूर्तिः। मुक्तामालाभूषस्त्यक्ता सप्रवरयोगिभिः सेव्यः। भक्ताखिलेष्टदायी पुरतो मम भवतु दक्षिणामूर्तिः। मुद्रामालामृतधटपुस्तकराजत्कराम्भोजः। मुक्तिप्रदाननिरतः पुरतो मम भवतु दक्षिणामूर्तिः। शोकार्चनपरितुष्टः शोकापह पादपङ्कजस्मरणः। लोकावनकृतदीक्षः पुरतो मम भवतु दक्षिणामूर्तिः। इति शृंगेरी श्रीजगद्गुरु श्री सच्चिदानंद शिवाभिनव नृसिंह भारती स्वामिभिः विरचितं श्री दक्षिणामूर्तिदशकं संपूर्णम्। पुन्नागवारिजातप्रभृति सुमस्रग्विभूषितग्रीवः। पुरगर्वमर्दनचणः पुरतो मम भवतु दक्षिणामूर्तिः। पूजितपदाम्बुजातः पुरुषोत्तमदेवराजपद्मभवैः। पूगप्रदकलानां पुरतो मम भवतु दक्षिणामूर्तिः। हालाहलोज्ज्वलगलः शैलादिप्रवरगणैर्वीतः। कालहं कृतिदलनः पुरतो मम भवतु दक्षिणामूर्तिः। कैलासशैलानलयो लीलालेशेन निर्मिता जानः। बालाब्जकृतावतंसः पुरतो मम भवतु दक्षिणामूर्तिः। चेलाजितकुन्ददुग्धोलोलः शैलाधिराजतनयायां फालविराजद्वह्निः पुरतो मम भवतु दक्षिणामूर्तिः। न्यग्रोधमूलवासी न्यकृतचन्द्रो मुखाम्बुजातेन पुण्यैकलभ्यचरणः पुरतो मम भवतु दक्षिणामूर्तिः। मन्दारानतत तेर्वृन्दारकवृन्दवन्दितपदाब्जः वन्दारुपूर्णकरुणः पुरतो मम भवतु दक्षिणामूर्तिः। मुक्तामालाभूषस्त्यक्ता सप्रवरयोगिभिः सेव्यः भक्ताखिलेष्टदायी पुरतो मम भवतु दक्षिणामूर्तिः। मुद्रामालामृतधटपुस्तकराजत्कराम्भोजः मुक्तिप्रदाननिरतः पुरतो मम भवतु दक्षिणामूर्तिः। शोकार्चनपरितुष्टः शोकापह पादपङ्कजस्मरणः लोकावनकृतदीक्षः पुरतो मम भवतु दक्षिणामूर्तिः। इति शृंगेरी श्री जगद्गुरु श्री सच्चिदानंद शिवाभिनव नृसिंह भारती स्वामिभिः विरचितं श्री दक्षिणामूर्ति दशकं संपूर्णम्। पुन्नागवारिजात प्रभृति सुमस्रग्विभूषितग्रीवः पुरगर्वमर्दनचणः पुरतो मम भवतु दक्षिणामूर्तिः। पूजितपदाम्बुजातः पुरुषोत्तमदेवराजपद्मभवैः पूगप्रदकलानां पुरतो मम भवतु दक्षिणामूर्तिः। हालाहलोज्ज्वलगलः शैलादिप्रवरगणैर्वीतः कालहं कृतिदलनः पुरतो मम भवतु दक्षिणामूर्तिः। कैलासशैलानलयो लीलालेशेन निर्मिता जानः बालाब्जकृतावतंसः पुरतो मम भवतु दक्षिणामूर्तिः। चेलाजितकुन्ददुग्धोलोलः शैलाधिराजतनयायां फालविराजद्वह्निः पुरतो मम भवतु दक्षिणामूर्तिः। न्यग्रोधमूलवासी न्यकृतचन्द्रो मुखाम्बुजातेन पुण्यैकलभ्यचरणः पुरतो मम भवतु दक्षिणामूर्तिः। मन्दारानतत तेर्वृन्दारकवृन्दवन्दितपदाब्जः वन्दारुपूर्णकरुणः पुरतो मम भवतु दक्षिणामूर्तिः। मुक्तामालाभूषस्त्यक्ता सप्रवरयोगिभिः सेव्यः भक्ताखिलेष्टदाही पुरतो मम भवतु दक्षिणामूर्तिः। मुद्रामालामृतधटपुस्तकराजत्कराम्भोजः मुक्तिप्रदाननिरतः पुरतो मम भवतु दक्षिणामूर्तिः। शोकार्चन परितुष्टः शोकापह पादपङ्कजस्मरणः लोकावनकृतदीक्षः पुरतो मम भवतु दक्षिणामूर्तिः। इति शृंगेरी श्री जगद्गुरु श्री सच्चिदानंद शिवाभिनव नृसिंह भारती स्वामिभिः विरचितं श्री दक्षिणामूर्ति दशकं संपूर्णम्।